श्रीगुरुभ्यो नमः हरिः ॐ आगमार्थं तु देवानाङ्गमनार्थं तु रक्षतां गुरुघण्टारवन्नित्यं देवताः पाललाञ्छनम् एष रक्षोहर श्रीमान्तर्वादविनाशनः अनेन घण्टामभ्यर्थवादयेत्ताम्रोहरं देहो देवालयः प्रोक्तो जीवो देवस्वामिनः यजैर्ज्ञाननिर्माल्यं सोऽहं भापेरपुरुरे उत्तप्तो जलकाञ्चनैररचितं तुङ्गाङ्गरङ्गस्थलं शुद्धस्फाटिकभित्तिका विलसते स्तम्भैश्चैमीश्वैः स्वारीश्चामररत्नाजषितैः शोभामहिर्मण्डितैः तत्रान्नीरपि चित्रशङ्खधवली प्रोद्भासते स्वस्तिकैः ताजालविलम्ब्रमण्डपैतैश्चेष्टसोपानकैः नानारत्नविनिर्मदैश्चकलैरत्यन्तरोभावहं माणिक्योज्ज्वलदीपदीप्तिरथिते लक्ष्मीविलासात्परं ध्यायैर्मण्डपवर्तनेषु कलशैः एवमिदं साधकः मण्डपं ध्यात्वा द्वारपालकपूजां करिष्ये ॐ पूर्वद्वारे द्वारश्रीमहाधात्रैर्मविधात्रैर्मः दक्षिणद्वारे द्वारश्रीर्माचण्डार्वः प्रतन्दार्वः पश्चिमद्वारे द्वारश्रीर्मा जजार्वः उत्तरद्वारे द्वारश्रीर्मः शङ्खनिधजैर्वः पुष्पनिधजैर्मः द्वारपालकपूजां समर्पयामि ॐ ह्रीं परमात्माद्यशेषगुरुपारम्भक्रमेण स्वगुरुपादां पूजं यावत्तावत् प्रणौमि आसनमन्त्रस्य पृथिव्याः मेरुपृष्ठ ऋषिः सुतलं छन्दः कूर्मो देवता आधारशक्तिकमलासनाजनवः प्रत्युत्वयाधृता लोकादेवित्वं विष्णुनाथृता पञ्चधारयमान् देवी पवित्रं गुरुडासनं कूर्मासनार्वः अपसर्पन्तु ते भूता ये भूता भूमि संस्थिताः ये भूता विघ्नकर्तारस्ते ऋषन्धुर्वाज्रा तीक्ष्णतमष्ट्रमहाकाजा कल्पान्तधारोपवा भैरवायरमस्तुभ्यमनुज्ञान् धातुवर्हसि अपक्रामन्तो भूताद्या सर्वे ते भूमिभारकाः सर्वेषामविरोधेन ब्रह्मकर्मसमारभे ॐ क्षं ब्रं लं यम् अस्त्राय फट् ॐ गुरुभ्यो नमः गङ्गणपतये दुर्गा जीवाक्षं क्षेत्रपालार्मसं सरस्वतीर्मापं परमात्मने नमः प्रणवस्य परब्रह्म ऋषिः दिवि गायत्री छन्दः परब्रह्म परमात्मा देवता प्राणायामे योगः ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ओमापो ज्योतिर्होदं ब्रह्मभूर्भुवस्वरों ॐ नमो नारायणाय गङ्गाद्या सर्वतीर्थाः सन्निहिताः सन्तु श्रीगङ्गे श्रीभागीरथी तच्छञ्जोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये स्वस्तिरस्मानुषेभ्यः ऊर्ध्वञ्जिगातुभयशरम्भिन्नोऽस्परे ॐ शान्तिः आत्मशरीरभिरस्तो कलशार्चनं करिष्ये कलशस्य मुखे विष्णुकण्ठे रुद्रसमाहिताः मूले तत्त्वसितो ब्रह्मा मध्ये मातृगणास्ताः कुक्षौ तदाग्रा सर्वे सप्तद्वीपा सुन्दराः ऋग्वेदोऽथ यजुर्वेदसामवेदो ह्यतरुणः अङ्गैश्च सर्वे कलहं समाहिताः अत्र गायत्री सावित्री शान्तपुष्टिकरी तथा आयान्तु मम देहस्य दुर्दक्षयकारकाः सर्वे समुद्राश्रितस्तीर्थानि जलधारदाः गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धुकावेरी जलेऽस्मिन् सन्निधिं कुरु कलशदेवताभ्योर्मः ध्यान आवाहनादि षोडशोपचारपूजा समर्पयामि स्वदक्षिणदिग्भागे भूमौ चतुरस्रमण्डलं कृत्वा व्यापकमण्डलाय नमः इति सम्पूज्य प्रक्षालितमाधारं शङ्खं निधाय ॐ इति प्रणवेन जलमापूर्य शङ्खाय नमः चक्राय नमः क्षं नरषीभव ठम् अमृतीभव शङ्खं चन्द्रार्कदैवत्यं मध्ये प्रणदेवता पृष्ठे प्रजापतिस्तत्र अग्रे गङ्गाधरस्वरे पाञ्चजन्याय पद्मगर्भाय धीमहि तन्न शङ्खप्रौर्यात् पाञ्चजन्याय पद्मगर्भाय धीमहि तन्न शङ्खप्रौर्यात् पाञ्चजन्याय पद्मगर्भाय धीमहि तन्न शङ्खप्रौर्यात् शङ्खतीर्थं कलशोदकेन निक्षिप्य देवस्य मूर्ध्निस्त्रिः प्रोक्ष्य पूजोपकरणं प्रोक्ष्य आत्मानं प्रोक्ष्य शङ्खमध्यस्थितोजं भ्रावितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यायुतं दहेत् आत्मने नमः अन्तरात्मने परमात्मने नमः गन्धपुष्पाक्षत धूपदीपनैवेद्यनमस्काराधिपोपचारपूजा समर्पयामि भो दीपदेवीरूपस्त्वं कर्मसाक्षीः विघ्नकृत यावत् कर्मसमाप्तिः स्यात् तावत्त्वं सुस्थिरो भव दीपाधारयन्त्रा नमः महालक्ष्मी नमः षोडशोपचारपूजा समर्पयामि शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनौ ध्यायेत् सर्वविघ्नोपशान्तरे ॐ स्वस्ति श्री कृष्णकृष्णाद्य भगवतो महाप्रभुस्य वासुदेवस्य विष्णोराज्ञया प्रवर्तमानस्य दिब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे महामेरोर्दक्षिणे पार्श्वे गोदावर्याः गोकर्णमण्डले शालिवाहर्षकवर्षे बौद्धावतारे अस्मिन् वर्तमानेन व्यावहारिके प्रभवादिषष्टिसंवत्सराणां मध्ये क्रोधिना ब्रह्मत्सरस्य दक्षिणायने वर्षऋतौ श्रावणमासे शुक्लपक्षे अद्य अष्टम्यां तिथौ वासरस्तु इन्दुवासरयुक्तायां शुभवार शुभयोग शुभकर्ण शुभतिथि शुभनक्षत्र युक्तायाम् एवं गुणविशेषण विशिष्टायां शुभतिथौ मम उपात्त दुरितक्षयद्वारा श्रीपरमेश्वर प्रीत्यर्थम् अनादि अविद्यावासनजा प्रवर्तमाने अस्मिन् महति संसारचक्रे विचित्राभिः कर्मगतिभिः विचित्रासु अनेकासु पशुपक्षिमृगादयोनिषु
पुनः पुनः अनेकधा जनित्वा केनापि पुण्यकर्म विशेषण इदानीन्तनमनुष्ये द्विजन्मविशेषं प्राप्तवतोः मधुसूदननामधेयस्य मखानक्षत्रे स्मराशोजातस्य राघवेन्द्रशेट्टिनामधेयस्य कृत्तिकानक्षत्रे जातस्य चैत्राकरोषि नाम्न्याः स्वातिनक्षत्रे तुलाराशोजातायाः नागनगौडरामगौडपाटीलनामधेयस्य रेवतीनक्षत्रे मीनराशोजातस्य मधुविकरणनामधेयस्य पूर्वाफल्गुनीनक्षत्रे जातस्य शिल्पा डीके नाम्न्याः भरणीनक्षत्रे जातायाः हरीशमल्लप्प कोल्कारनामधेयस्य पुष्यानक्षत्रे जातस्य अनिता प्रकाशनामधेयस्य भरणीनक्षत्रे जातस्य लोहितनामधेयस्य भरणीनक्षत्रे जातस्य प्रज्वलनामधेयस्य प्रज्वल्यरगट्टिमठनामधेयस्य उत्तराफल्गुनीनक्षत्रे जातस्य कट्टे बसवनामधेयस्य रेवतीनक्षत्रे जातस्य शिवकुमारनामधेयस्य षडानक्षत्रे जातस्य गंगाधरनामधेयस्य शिवप्प वरन्नवरनामधेयस्य धनिष्ठानक्षत्रे जातस्य श्रीनिवासनामधेयस्य उत्तराषाढानक्षत्रे जातस्य अश्वत्थनामधेयस्य कृत्तिकानक्षत्रे जातस्य शोभा रविकिरणनामधेयस्य शतभिषानक्षत्रे जातस्य दीपक महादेवप्प बलिगारनामधेयस्य पूर्वाभाद्रानक्षत्रे जातस्य मंजुनाथ पुट्टन्नमरनामधेयस्य रेवतीनक्षत्रे जातस्य निहालनामधेयस्य अनुराधानक्षत्रे जातस्य सन्तोषकुमारनामधेयस्य पुष्यानक्षत्रे जातस्य दोड्डबसप्पनामधेयस्य धनिष्ठानक्षत्रे जातस्य तिप्पेस्वामिनामधेयस्य पुष्यानक्षत्रे जातस्य अंबिकानाम्न्याः कृत्तिकानक्षत्रे जातायाः सृजन्नामधेयस्य श्रवणानक्षत्रे जातस्य शिवप्रसादनामधेयस्य मृगशिरानक्षत्रे जातस्य वेणुगोपालकृष्णनामधेयस्य मृगशिरानक्षत्रे जातस्य मादिगरसोमप्पनामधेयस्य रेवतीनक्षत्रे जातस्य संगम उमेश पार्वतीनाम्न्याः रेवती रोहिणीनक्षत्रे जातायाः गणपति मंजुनाथ वर्णेकरनामधेयस्य पूर्वाभाद्रानक्षत्रे जातस्य रामनाथ भजन्त्रीनामधेयस्य रेवतीनक्षत्रे जातस्य नागवेणीनाम्न्याः ज्येष्ठानक्षत्रे जातायाः सन्तोषनामधेयस्य शतभिषानक्षत्रे जातस्य रङ्गनाथनामधेयस्य पुष्यानक्षत्रे जातस्य लिङ्गराजनामधेयस्य अश्विनीनक्षत्रे जातस्य अनिलकुमारनामधेयस्य कृत्तिकानक्षत्रे जातस्य राघवे देवेन्द्रनामधेयस्य रेवतीनक्षत्रे जातस्य शशिधरनामधेयस्य श्रवणानक्षत्रे जातस्य महादेवस्वामिनामधेयस्य श्रवणानक्षत्रे जातस्य लिखितानञ्जप्पनामधेयस्य भरणीनक्षत्रे जातस्य ज्योति ईरण्णहञ्चिनाळनामधेयस्य स्वातिनक्षत्रे जातस्य दिनेशनामधेयस्य उराषाढानक्षत्रे जातस्य मंजुनाथरेड्डिनामधेयस्य मघानक्षत्रे जातस्य किरणकुमारनामधेयस्य मृगशिरानक्षत्रे जातस्य राघवेन्द्र रामनाथ मेहरवाडेनामधेयस्य उत्तराभाद्रानक्षत्रे जातस्य ज्योतिशेखरनामधेयस्य उत्तराभाद्रानक्षत्रे जातस्य राघवेन्द्रनामधेयस्य अनुराधानक्षत्रे जातस्य संजय सिद्धप्पदुड्डमणिनामधेयस्य उत्तराभाद्रानक्षत्रे जातस्य लोकेश नामधेयस्य भरणीनक्षत्रे जातस्य मनुराज शेट्टिनामधेयस्य धनिष्ठानक्षत्रे जातस्य अमित कुमार नामधेयस्य स्वातिनक्षत्रे जातस्य नागराज नामधेयस्य चित्तानक्षत्रे जातस्य विजयकुमार नामधेयस्य विनोद मठपति नामधेयस्य रोहिणीनक्षत्रे जातस्य हर्ष षण्मुख नामधेयस्य हस्तानक्षत्रे जातस्य प्रदीपन पुराले नामधेयस्य अश्विनक्षत्रे जातस्य लोकेश नामधेयस्य भरणीनक्षत्रे जातस्य श्वेता दीपक नामधेयस्य उत्तराभाद्रानक्षत्रे जातस्य ज्योतीनाम्न्याः उत्तराषाढानक्षत्रे जातायाः सवितानाम्न्याः धनिष्ठानक्षत्रे जातायाः अनिल नामधेयस्य कृत्तिकानक्षत्रे जातस्य शिवप्रसादनामधेयस्य आश्लेषानक्षत्रे जातस्य मंजुनाथनामधेयस्य पूर्वाभाद्रानक्षत्रे जातस्य चंद्रशेखर BR नामधेयस्य रोहिणीनक्षत्रे जातस्य लोकेश उच्चय्य इब्बुडिनामधेयस्य इब्बडिनामधेयस्य अश्विनीनक्षत्रे जातस्य महान्तेश चंद्रय्य उडचिमठनामधेयस्य मघानक्षत्रे जातस्य किरण नामधेयस्य मृगशिरानक्षत्रे जातस्य कंठशानाम्न्याः मृगशिरानक्षत्रे जातायाः पवित्रा रविगोपाल नामधेयस्य उत्तराषाढानक्षत्रे जातस्य अर्पितानाम्न्याः अर्पितानाम्न्याः हस्तानक्षत्रे जातस्य रविचन्द्रनामधेयस्य रोहिणीनक्षत्रे जातस्य गणेश CM नामधेयस्य कृत्तिकानक्षत्रे जातस्य भोजप्पाक्ष नामधेयस्य पूर्वाषाढानक्षत्रे जातस्य यशोदा नागराज काम्बळे नामधेयस्य मूलानक्षत्रे जातस्य वीरेश कुप्परेड्डी नामधेयस्य अश्विनीनक्षत्रे जातस्य गणपति सत्यनारायण शर्मणः शतभिषानक्षत्रे कुम्भनाशो जातस्य रमेश नामधेयस्य चित्तानक्षत्रे जातस्य गुरुनाथ
अलगौड गडाडिनामधेयस्य ज्येष्ठानक्षत्रेजातस्य लोकनाथनामधेयस्य भरणीनक्षत्रेजातस्य मंजुनाथनामधेयस्य कृत्तिकानक्षत्रेजातस्य रमेशनामधेयस्य रोहिणीनक्षत्रेजातस्य सुरेश देवशेट्टरनामधेयस्य ज्येष्ठानक्षत्रेजातस्य प्रवीण कुमार पाउलूरीनामधेयस्य आश्लेषानक्षत्रेजातस्य शंकर शेट्टिगार नामधेयस्य स्थानक्षत्रेजातस्य शिवु HR नामधेयस्य श्रवणानक्षत्रेजातस्य मोहिनी नाम्न्याः पूर्वा पुब्बानक्षत्रसिंहराशौजातस्य बसवराज नामधेयस्य आर्द्रानक्षत्रेजातस्य दिशा नाम्न्याः पूर्वाभाद्रानक्षत्रेजातस्य रमेश नामधेयस्य चित्तानक्षत्रेजातस्य शरत् नामधेयस्य श्रवणानक्षत्रेजातस्य प्रज्वल नामधेयस्य प्रसोनक्षत्रेजातस्य मंजुनाथ हुलिकट्टि नामधेयस्य पूर्वाफल्गुनी नक्षत्रेजातस्य प्रभाकर नामधेयस्य दृष्टानक्षत्रेजातस्य जगन्नाथ नामधेयस्य श्रवणानक्षत्रेजातस्य विजय कुमार नामधेयस्य बृहदानक्षत्रेजातस्य KS राजू नामधेयस्य चित्तानक्षत्रेजातस्य दिनेश नामधेयस्य विशाखानक्षत्रेजातस्य चंद्रशेखर नामधेयस्य रेवतीनक्षत्रेजातस्य हरीश नामधेयस्य प्रसोनक्षत्रेजातस्य वेंकटेश नामधेयस्य रेवतीनक्षत्रेजातस्य कुमारस्वामी रावजी नामधेयस्य शतभिषानक्षत्रेजातस्य सौम्या अय्यन नामधेयस्य चित्तानक्षत्रेजातस्य विनय कुमार नामधेयस्य प्रसोनक्षत्रेजातस्य दिलीप A नामधेयस्य पूर्वाभाद्रानक्षत्रेजातस्य कीर्तना तिम्मप्प ಬಳಗಾನ್ ಊರನಾಮಧೇಯस्य ಶ್ರವಣಾನಕ್ಷತ್ರೇಜಾತस्य ಎಸ್ ರುಕ್ಮಿಣಿ ಅರುಣ್ ನಾಮಧೇಯस्य ಸ್ವಾತಿನಕ್ಷತ್ರೇಜಾತस्य ವರಮಹಾಲಕ್ಷ್ಮೀನಾಮಧೇಯस्य ರೋಹಿಣೀನಕ್ಷತ್ರೇಜಾತस्य ನಾಗರಾಜನ ನಾಮಧೇಯस्य ಅನುರಾಧಾನಕ್ಷತ್ರೇಶ್ರೀಗಣಾಶೋಜಾತस्य ಹೇಮಂತನಾಮಧೇಯस्य ಆಶ್ಲೇಷಾನಕ್ಷತ್ರೇಜಾತस्य ಮೇಘನಾ ಹೆಗಡೆನಾಮಧೇಯस्य ಮೇಘಾ ಹೆಗಡೆನಾಮಧೇಯस्य ಮಘಾನಕ್ಷತ್ರೇಜಾತस्य ಕಾಂತರಾಜನಾಮಧೇಯस्य ಮೃಗಶಿರಾನಕ್ಷತ್ರೇಜಾತस्य ಅನ್ನಪೂರ್ಣ ಚಂದ್ರಪ್ಪ ನಾಡಗೌಟನಾಮಧೇಯस्य भरणी नक्षत्रेजातस्य गिरीश नामधेयस्य बृहदानक्षत्रेजातस्य मल्लनगौड H पाटिल नामधेयस्य मूलानक्षत्रेजातस्य जितेन्द्र नामधेयस्य उत्तराषाढानक्षत्रेजातस्य नागराज राव नामधेयस्य रेवतीनक्षत्रेजातस्य बालू नामधेयस्य मघानक्षत्रेजातस्य मल्लिकार्जुन नामधेयस्य उत्तराषाढानक्षत्रेजातस्य रुद्रेश नामधेयस्य स्वाधीनक्षत्रेजातस्य राहुल नामधेयस्य चित्तानक्षत्रेजातस्य सिद्धलिंगप्प नामधेयस्य स्वाधीनक्षत्रेजातस्य शिवकुमार नामधेयस्य भरणीनक्षत्रेजातस्य विद्या आनंद नामधेयस्य रोहिणीनक्षत्रेजातस्य दिनेश नामधेयस्य आश्लेषानक्षत्रे कर्काटकनाशोजातस्य नितीश कुमार नामधेयस्य मूलानक्षत्रेजातस्य राजेश्वरी नाम्न्याः चित्तानक्षत्रेजातस्य जनार्दन पाण्डुरंग नायक नामधेयस्य आश्लेषानक्षत्रे कर्काटकनाशोजातस्य श्रेया नाम्न्याः श्रवणानक्षत्रे मकरनाशोजातायाः शशिकला नाम्न्याः उत्तराषाढानक्षत्रेजातायाः गंगाधरय्य नामधेयस्य अनुराधानक्षत्रे वृश्चिकनाशोजातस्य रेवण सिद्धप्प नामधेयस्य भरणीनक्षत्रेमेषनाशोजातस्य अंबिका नाम्न्याः उत्तराषाढानक्षत्रेजातायाः शशिराज नामधेयस्य अश्विनीनक्षत्रेजातस्य दीपक नामधेयस्य कृत्तिकानक्षत्रेजातस्य पुष्पाकर नामधेयस्य पुष्यानक्षत्रेजातस्य गिरीश BT नामधेयस्य उत्तराभाद्रानक्षत्रेजातस्य कवना नाम्न्याः आर्द्रानक्षत्रेजातायाः तेजस्कुमार नामधेयस्य विशाखानक्षत्रेजातस्य राचय्य रुद्रस्वामी मठ नामधेयस्य धनिष्ठानक्षत्रेजातस्य माणिगे गुणसिन्धु नामधेयस्य नाम्न्याः धनिष्ठानक्षत्रेजातायाः कल्मेश लंबी नाम्न्याः नामधेयस्य वृषणानक्षत्रेजातस्य रवि यल्लप्प निंगप्पनवर नामधेयस्य पुष्यानक्षत्रेजातस्य पवित्रा नाम्न्याः उत्तराषाढानक्षत्रेजातस्य सुमन नामधेयस्य उत्तराषाढानक्षत्रेजातस्य मुरली नामधेयस्य अश्विनीनक्षत्रेजातस्य रमेश मनियप्प कुंभार नामधेयस्य चित्तानक्षत्रेजातस्य मंजुनाथय्य नामधेयस्य उत्तराफल्गुनीनक्षत्रेजातस्य विनोद अवर कुलाल नामधेयस्य रोहिणीनक्षत्रेजातस्य चंद्रशेखर नामधेयस्य ज्येष्ठानक्षत्रेजातस्य विश्वन्न ईरण्ण हंचिनाड विश्वनाथ ईरण्ण हंचिनाड नामधेयस्य रेवतीनक्षत्रेजातस्य विनय नामधेयस्य पुराषाढानक्षत्रेजातस्य लता नाम्न्याः स्थानक्षत्रेजातस्य जातायाः दिनेश नामधेयस्य उत्तराभाद्रानक्षत्रेजातस्य संतोष B नामधेयस्य शतभिषानक्षत्रेजातस्य षण्मुख D नामधेयस्य स्थानक्षत्रेजातस्य सुष्मा नाम्न्याः पूर्वाषाढानक्षत्रेजातायाः लिंगराज नामधेयस्य भरणीनक्षत्रेजातस्य नवीन नामधेयस्य अनुराधानक्षत्रे वृश्चिकराशोजातस्य विजयेन्द्र नामधेयस्य अश्विनीनक्षत्रेजातस्य शिवराज नामधेयस्य रोहिणीनक्षत्रेजातस्य रघु नामधेयस्य मूलानक्षत्रेजातस्य सीताराम नामधेयस्य वृषणानक्षत्रेजातस्य चेतना नाम्न्याः अश्विनीनक्षत्रेजातायाः कुमार नामधेयस्य अश्विनीनक्षत्रेजातस्य भारत नामधेयस्य पूर्वाषाढानक्षत्रेजातस्य प्रसन्न ईश्वर्या नाम्न्याः स्थानक्षत्रेजातायाः नीलकंठ शिवशरणप्प पाली नामधेयस्य उत्तराषाढानक्षत्रेजातस्य रवि नामधेयस्य मूलानक्षत्रेजातस्य सुनील कुमार नामधेयस्य मघानक्षत्रेजातस्य
सुनील कुमार नामधेयस्य कृतिका नक्षत्रेणातस्य पुट्टचन्नम्मा नाम्न्याः रेवती नक्षत्रेणाताजाः योगीश नामधेयस्य मूला नक्षत्रेणातस्य बसवराज दुड्डमणि नामधेयस्य मूला नक्षत्रेणातस्य चंदन कुमार नामधेयस्य पूर्वाभाद्रा नक्षत्रेणातस्य चित्रा नाम्न्याः रेवती नक्षत्रेणाताजाः लिखित नामधेयस्य भरणी नक्षत्रेणातस्य गणेश नामधेयस्य शुभ नक्षत्रे शुभनाशोजातस्य विनोद कुमार नामधेयस्य कृतिका नक्षत्रेणातस्य वृंदा नाम्न्याः उत्तराभाद्रा नक्षत्रेणाताजाः सीता नाम्न्याः रोहिणी नक्षत्रेणाताजाः राजशेखर नामधेयस्य चित्ता नक्षत्रेणातस्य मंजुला रमेश नामधेयस्य मघा नक्षत्रेणातस्य अविनाश भैरेश नामधेयस्य पूर्वाषाढ़ा नक्षत्रेणातस्य श्रीराम नंदगांव नामधेयस्य विशाखा नक्षत्रेणातस्य कृष्ण नरसिंह नामधेयस्य वृषरा नक्षत्रेणातस्य शिल्पा नाम्न्याः दृष्टा नक्षत्रेणाताजाः विष्णु विनय नामधेयस्य रोहिणी नक्षत्रेणातस्य संतोष कुमार नामधेयस्य अश्विनी नक्षत्रेणातस्य शालिनी आर नामधेयस्य हस्ता नक्षत्रेणातस्य नटराज नामधेयस्य ज्येष्ठा नक्षत्रेणातस्य दरगप्प आदर नामधेयस्य कृतिका नक्षत्रेणातस्य महेन्द्री नामधेयस्य मघा नक्षत्रेणातस्य जाताजाः विश्वनाथ नामधेयस्य अश्विनी नक्षत्रेणातस्य सतीश नामधेयस्य मघा नक्षत्रेणातस्य विनोद नामधेयस्य रोहिणी नक्षत्रेणातस्य किरण कुमार नामधेयस्य वृषरा नक्षत्रेणाताजाः हेमा सुरेश नामधेयस्य मूला नक्षत्रेणाताजाः किरण नामधेयस्य वृषरा नक्षत्रेणातस्य सुकुमार माणिक कोलेकर नामधेयस्य श्रवणा नक्षत्रेणाताजाः जातस्य शिवकुमार नामधेयस्य रोहिणी नक्षत्रेणातस्य अशोक नामधेयस्य अश्विनी नक्षत्रेणातस्य नंदकुमार नामधेयस्य पुष्या नक्षत्रेणातस्य शिशिरा सी शेट्टी नामधेयस्य उत्तराषाढ़ा उत्तराफल्गुनी नक्षत्रेणातस्य विनय कुमार नामधेयस्य अश्विनी नक्षत्रेणातस्य सुब्रह्मण्य नामधेयस्य मघा नक्षत्रेणातस्य सोमशेखर नामधेयस्य पूर्वाभाद्रा नक्षत्रेणातस्य जगदीश नामधेयस्य उत्तराभाद्रा नक्षत्रेणातस्य कीर्ति एचके नामधेयस्य पुनर्वसु नक्षत्रेणातस्य विद्या नाम्न्याः आरद्रा नक्षत्रेणाताजाः ममता नाम्न्याः मघा नक्षत्रेणाताजाः चंद्रा नाम्न्याः वृषरा नक्षत्रेणातस्य ऋतिक कुमार नामधेयस्य मूला नक्षत्रेणातस्य नागराज मणिवाणर नामधेयस्य उत्तराफल्गुनी नक्षत्रेणातस्य मंजुनाथ नामधेयस्य मघा नक्षत्रेणातस्य संतोष नामधेयस्य शतभिषा नक्षत्रेणातस्य मंजुनाथ नामधेयस्य आर्द्रा नक्षत्रेणातस्य अभिराम नामधेयस्य उत्तराफल्गुनी नक्षत्रेणातस्य भरत मेवाड़ नामधेयस्य मूला नक्षत्रेणातस्य प्रफुल्ल चंद्र शेट्टी नामधेयस्य उत्तराषाढ़ा नक्षत्रेणातस्य अनिल नामधेयस्य अश्विनी नक्षत्रेणातस्य चन्न बसय्य हिरेमठ नामधेयस्य अनुराधा नक्षत्रेणातस्य पंचाक्षरी नामधेयस्य नंजम्मा नाम्न्याः अश्विनी नक्षत्रेणातस्य जोष्मिता नाम्न्याः श्रवणा नक्षत्रेणातस्य श्रीनिवासन नामधेयस्य पूर्वाभाद्रा नक्षत्रेणातस्य लोकेश नामधेयस्य भरणी नक्षत्रेणातस्य दिनेश नामधेयस्य चित्ता नक्षत्रेणातस्य वीरेश षण्मुखय्य देवरगिरिनमठ नामधेयस्य रोहिणी नक्षत्रेणातस्य सेवन्ती नाम्न्याः पूर्वाभाद्रा नक्षत्रेणातस्य शरणबसप्प नामधेयस्य ज्येष्ठा नक्षत्रेणातस्य तिलका महेश नामधेयस्य चित्ता नक्षत्रेणातस्य महेश नामधेयस्य पुनसो नक्षत्रेणातस्य शिवकुमार मद्दिन शाहपुर नामधेयस्य मघा नक्षत्रेणातस्य कैलाश नामधेयस्य मघा नक्षत्रेणातस्य गिरी बाबू नामधेयस्य उत्तराफल्गुनी नक्षत्रेणातस्य वीरेन्द्र स्वामीति नामधेयस्य पुष्या नक्षत्रेणातस्य हरीश विजय नामधेयस्य पुनसो नक्षत्रेणातस्य सूर्यनारायण कंबर नामधेयस्य धनिष्ठा नक्षत्रेणातस्य संतोष नामधेयस्य विशाखा नक्षत्रेणातस्य हर्षा नाम्न्याः पुनसो नक्षत्रेणाताजाः हरीश नामधेयस्य पुष्या नक्षत्रेणातस्य अरुण कुमार नामधेयस्य नक्षत्रेणातस्य प्रसूत नामधेयस्य श्लेषा नक्षत्रेणातस्य पृथ्वीराज नामधेयस्य चित्ता नक्षत्रेणातस्य अनिल कुमार चन्नप्पगौड नामधेयस्य पूर्वाभाद्रा नक्षत्रेणातस्य श्रीधर दम्मूर नामधेयस्य अश्विनी नक्षत्रेणातस्य नंदेश अंबिका नामधेयस्य उत्तराषाढ़ा नक्षत्रेणातस्य चंद्रशेखर नामधेयस्य रेवती नक्षत्रे मीनराशोजातस्य शिल्पा धर्मेन्द्र कुमार नामधेयस्य अनुराधा नक्षत्रेणातस्य विरूपाक्षगौड नामधेयस्य स्वाति नक्षत्रेणातस्य अभिज्ञा नाम्न्याः कृतिका नक्षत्रेणाताजाः रमेश कुमार नामधेयस्य स्वाति नक्षत्रेणातस्य सुनीता जी के नामधेयस्य शतभिषा नक्षत्रेणातस्य आदर्श नामधेयस्य भरणी नक्षत्रे मेषराशोजातस्य राजप्पा नामधेयस्य स्वाति नक्षत्रे तुलाराशोजातस्य होय्सळ नामधेयस्य पुष्या नक्षत्रेणातस्य विनुता नाम्न्याः रोहिणी नक्षत्रेणातस्य हर्षित गौड नामधेयस्य आश्लेषा नक्षत्रे कर्काटक राशोजातस्य नागेश नामधेयस्य अनुराधा नक्षत्रेणातस्य अमृते बल्ली नामधेयस्य अश्विनी नक्षत्रेणातस्य गीता राजेश नामधेयस्य धनिष्ठा नक्षत्रेणातस्य अर्जुन नामधेयस्य पुष्या नक्षत्रेणातस्य तारानाथ शेट्टी नामधेयस्य अश्विनी नक्षत्रेणातस्य गायत्री नाम्न्याः ज्येष्ठा नक्षत्रेणातस्य किरण कुमार नामधेयस्य
ज्येष्ठान् कृते जातस्य कुमार नामधेयस्य धनिष्ठान् कृते जातस्य श्रुति नाम्न्याः मगान् कृते जाताजाः रेणुकप्प नामधेयस्य स्वातीन् कृते जातस्य प्रदीप नामधेयस्य चित्रान् कृते जातस्य नागेश नामधेयस्य अनुराधान् कृते जातस्य शान्तराज नामधेयस्य उत्तराभाद्रान् कृते जातस्य किम्पे गौड नामधेयस्य वृषिरान् कृते जातस्य महेश नामधेयस्य सुनील कृते जातस्य मंजुनाथ हेरूर नामधेयस्य रोहिणी नक्षत्रे जातस्य नवीन नामधेयस्य वृषिरान् कृते जातस्य बिन्दुराज नामधेयस्य मूलान् कृते जातस्य शशिकुमार नामधेयस्य श्रवणान् कृते जातस्य मंजुनाथ नामधेयस्य रोहिणी नक्षत्रे जातस्य बसवराज नामधेयस्य ज्येष्ठान् कृते जातस्य अश्विन नायक नामधेयस्य रोहिणी कृते जातस्य सुब्बण्ण हुद्लूर नामधेयस्य पूर्वाभाद्रा नक्षत्रे जातस्य सौम्या नाम्न्याः वृषिरान् कृते जातस्य महादेव ज्योत्यबोधे नामधेयस्य रेवती नक्षत्रे जातस्य राजेश नामधेयस्य उषा नक्षत्रे जातस्य रामाञ्जनेय नामधेयस्य श्री नक्षत्रे जातस्य मधुकर शर्मणः स्वाति नक्षत्रे तुलाराशो जातस्य विजय पद्म स्वनामधेयस्य पुराभाद्रा नक्षत्रे जातस्य सर्वेषां सहकुटुम्बानां क्षेमस्थैर्यवीर्य अभज आजुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षाख्य चतुर्विधफलपुरुषार्थसिद्ध्यर्थं समस्तविधसौभाग्यप्राप्त्यर्थं सर्वेषाम् आस्तिकभक्तमहाजनानां सपुत्रः पुत्रिकयोः सभ्रातृकयोः साश्रितबन्धुजनवर्गयोश्च जन्माभ्यासात् जन्मप्रभृति एतत्क्षणपर्यन्तं बाल्ये वयसि कौमारे यौवने वार्धकेषु च जाग्रत्स्वप्नसुप्त्यवस्थासु मनोवाक्कायकर्मेन्द्रियज्ञानेन्द्रियव्यापारैः कामक्रोधलोभमोहमदमात्सर्यादिभिः सम्भावितानाम् अस्मिन् जन्मनि पूर्वजन्मनि जन्मजन्मान्तरेषु च ब्रह्महत्यासुरापानस्वर्णस्तेज गुरुतल्पगमन उद्धूतानां समरूपपातकानां निक्षिप्तायाः शरणागतायाः प्रव्राजितायाः संसर्गनिमित्तानाम् असत्प्रतिग्रह प्रक्षच्छेदधान्यरूप्य परस्तेजशीक्षूद्रप्रेष्यत्व अन्तहीनसख्य सुतत्यागदारविक्रय मातृद्रोह पितृद्रोह गुरुद्रोह स्वामिद्रोह कृतघ्नत्वनिष्ठुरभाषण क्षेत्रहरणादि आदताजित्वदोषपरिहारार्थम् दत्तापहरण प्रेष्यत्वविघातन परपञ्चन परनिन्दन परधन परदारापहरण मांसादि निषिद्धभक्षणनिमित्तानां गार्हस्थ्य पञ्चमहायज्ञादि अकरणनिमित्तानां महापातकानाम् अतिपातकानाम् उपपातकानां समपातकानां सङ्कलीकरणानां निधीकरणानां अपात्रीकरणानां जातिभ्रंशकरणानां प्रकीर्णकानां जाग्रतः सकृत्कृतानाम् अज्ञानतश्च अभ्यस्तानां निरन्तराभ्यस्तानाम् एवं नवानां नवविधानां बहूनां बहुविधानां सर्वेषां पापानाम् अपनोदनार्थं महादेवादीनां प्रसादसिद्ध्यर्थम् आदित्यात्मक श्रीरुद्रप्रसादसिद्ध्यर्थं शरीरे वर्तमानवर्तिष्यमाण समस्त रोगपीडपरिहारद्वारा क्षिप्र आरोग्यसिद्ध्यर्थम् इष्टदेवता कुलदेवता प्रसादसिद्ध्यर्थं प्रसादेन करिष्यमाण कर्मणः अतिशयफलसिद्ध्यर्थं परेः कृत क्रियमाण करिष्यमाण सकल मन्त्रतन्त्रयन्त्रौषधभिषचूर्ण प्रयोगकृत्याजनित सकल उपद्रवशान्त्यर्थम् आध्यात्मिक आदिदैविक आदिभौतिक नव नवजनिततापत्रयनिवृत्त्यर्थं गृहे वसदां द्विपदां चतुष्पदां च नीरोग्यशतायुष्यसिद्ध्यर्थं पुत्रपौत्र धनधान्यतेजो लक्ष्म्यादि सकलसम्पत्समृद्ध्यर्थम् श्रीबसवेश्वरक्षेत्रे सान्निध्याभिवृद्धिपूर्वक नित्योत्सवपक्षोत्सवमासोत्सव संवत्सरोत्सवादीनां दिने दिने अभिवृद्ध्यर्थं क्षेत्रे संकल्पित जीर्णोद्धारकार्यः निर्विघ्नेन परिसमाप्त्यर्थं श्रीबसवेश्वरस्य पूर्ण अनुग्रह प्रसादसिद्ध्यर्थं श्रीपरमेश्वरप्रीत्यर्थम् अतिरुद्रमहाजागमहाप्रायश्चित्तमङ्गलशिवाराधनं कर्म करिष्ये इदानीं शिवाराधनं कर्म करिष्ये निर्विघ्नेन परिवाप्त्यर्थं गणपतिपूजा प्रार्थनं करिष्ये हस्ते दूर्वाक्षतान् गृहीत्वा गणपतिं ध्यायेत् ओं गणानान्त्वा गणपतिं भवामहे कविं कवीन उपमश्रवस्त्वं ज्येष्ठान् ब्रह्मणां ब्रह्मणस्पद आनश्नुतिभिस्सीधातम् ओं भूर्भुवस्वरों श्रीमन्महागणाधीश्वरम् आवाहयामि महागणपतये नमः ध्यानं समर्पयामि आवाहनं पाद्मर्घ्यं पूजां करिष्ये ओं सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः बालचन्द्राय नमः गजाननाय नमः महागणपतये नमः द्वादशनाम पूजां समर्पयामि धूपमाघ्रापयामि वनस्पतिरसोत्पन्नो गन्धाढ्यो धूपोत्तमः आघ्रेजस्रवदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि धूरसि धूर्धूर्वन्तं धूर्वजं वजन्धूर्वावः धूपमाघ्रापयामि साज्यन्द्रिवत्संयुक्तं वह्निराजोरितं मजा दीपं ग्रहाणदेवेश त्रैलोक्यतिमिरापः दीपं दर्शयामि नैवेद्यार्थे विश्वामित्र ऋषिः
गायत्री छन्दस्विता देवता तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अमृती भव सत्यं त्वत्तेन परिषिञ्चामि महागणप्रजये नमः नैवेद्यार्थे इदं कदलीफलं महानैवेद्यनिवेदयामि अमृतमस्तु अमृतो भस्मसि स्वाहा ॐ प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा दानाय स्वाहा मानाय स्वाहा ॐ ब्रह्मणे स्वाहा कृपया परिरक्षितां मध्ये समर्पयामि महागणपतये नमः समर्पित कदलीफलं महानैवेद्यं विसर्जयामि तृप्तिरस्तु कुम्भोदराय नमः तृप्तिरस्तु क्षेत्रस्याधिपतिं प्रार्थयेत् क्षेत्रस्य पतिना विजगं हितेन विरजामसि रामश्वं पोषयत्नासरो प्रणीर्षे क्षेत्रपालाय नमः वास्तोष्पदे प्रजानीहिस्मान् स्वावेशो अनमीवो भवानः यत्त्वेव हे प्रतिन्नोजुरस्वसन्न एतद्विपदेशन्दसुप्रे अमी महावास्तोष्पदे विश्वारूपाण्डाभिषन् सखा सुषेव एदिनः गणपति क्षेत्रपाल वास्तोष्पदिभ्यां नमः प्रार्थयामि नमस्करोमि हिरण्यगर्भस्समवर्तनाग्रे भूतस्थिरानपतिरेकासीत् सदाधार पृथिवीन्द्यामुदेवाङ्गस्मै देवाय हविषा विधेम सुवर्णपुष्पदक्षिणां समर्पयामि ॐ नमो हिरण्यवाहपेसे तान्ये दिशां च वदते नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां वदते नमो नमः सस्मिञ्जराय तुषीपते पथीनां वदते नमो नमो वृषाय वृक्षाधिनेत्रां वदते नमो नमो हरिकेशायोपवीतने वृक्षाणां वदते नमो नमो भवस्य हेत्ते जगतां वदते नमो नमो रुद्राजाविने क्षेत्राणां वदते नमो नमः सूताजाहञ्जाजवनानां वदते नमो नमो रोहिताय स्थपतये वृक्षाणां वदते नमो नमो मन्त्रिणे वाणिजाय कक्षाणां वदते नमो नमो भुवन्तये वायुस्वायुषधीनां वदते नमो नमः उच्चैर्घोषाय क्रन्दते पत्नीनां वदते नमो नमः स्नवीताय धावते सत्त्वनां वदते नमः नमः सहमानाय व्याधिनीनां वदते नमो नमः ककुभाय निषङ्गिणे सेनानां वदते नमो नमो निषङ्गिण इषुरिमते दुष्कराणां वदते नमो नमो वञ्चते परिवञ्चते स्ताजूनां वदते नमो नमो चेतवे परिचराजारण्यानां वदते नमो नमः श्रिकादिभ्यो दिघागं सद्भ्यो मुष्टदां वदते नमो नमो श्रीमद्भ्यो नक्कन्दरभ्यस्तवन्तानां वदते नमो नमः उष्णीषिणे गिरिजराजकुलुञ्चानां वदते नमो नमः इषवद्भ्यो दन्वाविभ्यश्च ओ नमो नमः आत्मनानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्युद्भ्यश्च वो नमो नमः आसीनेभ्यश्च दानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो अश्वेभ्योऽष्टपतिभ्यश्च वो नमः नमः व्याधिनेभ्यो विद्धिन्देभ्यश्च वो नमो नमः उगनाभ्यस्त्रिगुंसेभ्यश्च वो नमो नमः क्षेभ्यो स्वरिभ्यश्च वो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः महाभ्यः क्षुल्लकेभ्यश्च वो नमो नमः ऋतिभ्योऽर्थेभ्यश्च वो नमो नमः रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यस्तेनादिभ्यश्च वो नमो नमः क्षत्रभ्यः सङ्ग्रहेभ्यश्च वो नमो नमः सक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः कुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषकृभ्यो धन्वकृभ्यश्च वो नमो नमः मृगरुभ्यश्वरिभ्यश्च वो नमो नमः श्वभ्यष्टपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च प्रचोदये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युत्पकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च क्षिपिपिष्टाय च नमो मीधुष्टमाय च सुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयते च नमो वृद्धाय च संवृद्धने च नमो अग्रिजाय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्रजाय च शीभ्याय च नमः ऊर्जाय च वृत्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगुद्धाय च नमो जसंज्ञाय च बुद्धिजाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः पूर्वपर्याय च खल्याय च नमः श्लोक्याय च वधान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आश्रुताय च नमः शूराय च विभिन्नते च नमो ब्रह्मणे च वरोधिने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्टवे च प्रवर्षाय च नमो धूताय च प्रहिताय च नमो निषङ्गणे च श्रुतिमते च
च नमस्तीक्ष्णेश वेदायुधने च नमस्वायुधाय च सुधन्वने च नमस्रुत्याय च पथ्याय च नमस्काट्याय च नीत्याय च नमस्सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः एभ्यजाय च ऋत्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च अशुभतये च नमो उग्राय च भीमाय च नमो ग्रेवधाय च दूरेवधाय च नमो हन्त्रे च हरीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय च नमः शम्भवे च मधोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च भार्याय च नमः त्रिवर्णाय च गोत्रणाय च नमः आचार्याय च नाद्याय च नमः शिष्याय च भेन्याय च नमः सिकत्याय च प्रबाह्याय च नम इरण्याय च प्रपथ्याय च नमः शिंशिलाय च क्षरणाय च नमः कवर्धने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेष्ठ्याय च नमः काट्याय च यश्वरेष्ठ्याय च नमो हृदयाय च वेष्ठ्याय च नमः पागुंभव्याय च रजस्याय च नमः शिष्याय च हरित्याय च नमो लोप्याय चोरप्याय च नमः ऊर्जाय च सोम्याय च नमः स्पृण्याय च वर्णशद्याय च नमोपगुरवाणाय चाभिघ्नते च नमः आखिलते च प्रखिलते च नमो वह्किरिकेभ्यो देवानागंहृतेभ्यो नमो क्षीणकेभ्यो नमो विचिन्नत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीमुखेभ्यः ॐ शान्तिः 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 ॐ सहस्राणि सहस्रथा बाहुवोस्तव हेतजः तासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशोजे रुद्राधिभूम्यां तेषागं सहस्रजो देव तन्वारिन्मसि ॐ भूर्भुवस्वरों साम्ब सदाशिवरुद्राय आवाहयामि आवाहित साम्ब सदाशिवरुद्राय नमः ध्यानं समर्पयामि आवाहनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि स्नानं करिष्ये ॐ नमो भगवते रुद्राय हरिः ॐ नमस्ते रुद्रमञ्जव उतो दैशवे नमः नमस्ते अस्तु धन्वने बाहुभ्यां दते नमः यात इषु शिवतमा शिवं बभूवते तनुः शिवाशरव्या जातवतजानो रुद्रमणजा याते रुद्रशिवा तनूरघोरा पापकाशिनी तजानस्तनुवाशन्तमजा गिरिशन्ताभिजाकशीः यामिषुं गिरिशन्तहस्ते विभृषस्तवे शिवाङ्गिरित्रतां कुरुमाहिकुं सेः पुरुषं जगत् शिवे नवतसा त्वा गिरीशाच्छावदामसि यथा नः सर्वमिज्जगरयक्ष्मगुं सुमनासत अध्यबोधदधिभक्ता प्रथमो दैव्योऽभिषगे हेयश्च सर्वान् ब्रह्मजं सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रसुमङ्गलः ये ते भागं रुद्राभितो दिक्षुश्रिताः सहस्रशो वैशाखं हेड इमहे असौ यो वसर्पतिनीलग्रीवो विलोहितः उदयनं गोपादृशन्नदृशन्नदहार्यः उदयनं विश्वाभूतादृशदृष्टो वृणयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय वीडुरे अथोजे अस्य सत्त्वारोहन्तेभ्यो करन्नवः प्रमुञ्च धन्वनस्वभुजोरार्त्मजोर्जां याश्च ते हस्तैषवः पराता भगवोपः अवतत्यथनुष्पकं सहस्राक्षतदेशुधे निशीर्यशल्यानां मुखा शिवो न स्तवनाभव विद्यन्धनुः कवर्तिनो विशल्यो बाणवागं उत अनेशन्नस्तेतम आभुरस्य निषङ्गतिः याते हेतर्मेषुष्टमहस्ते बभूवते तनुः तजास्मान् विश्वतस्त्वजक्ष्मजा परिभुजा नमस्ते अस्त्वाजुधाजानातदाजुधष्टवे उभाभ्यां तथे नमो बाहुभ्यां तव सन्दुरे परिते सन्दरो हेतुरस्मान् मृणक्व विश्वतः अथो ज इषुधिस्तभारे अस्मन्निधेहितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे नाम्ये दिशां च वरदे नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां वरदे नमो नमः पिङ्गराय ऋषीपदे पथीतां वरदे नमो नमो बभ्रुषाय विव्याधिनेन्नानां वरदे नमो नमो हरिकेशायोपवीतने विष्टानां वरदे नमो नमो भवत्हेत्यै जगतां वरदे नमो नमो रुद्राय तथा क्षेत्राणां वरदे नमो नमः सूतायां जायवनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां वरदे नमो नमो मन्त्रिणे वाणिजाय कक्षाणां वरदे नमो नमो भुवन्तये वारिवस्कराजौषधीनां वरदे नमो नमः उच्चैर्घोषाय क्रन्दते वृत्तीनां वरदे नमो नमः कृष्णवीताय धावते
सत्त्वनां पतये नमः नमः सहमानाय व्याधिनीनां पतये नमो नमः ककुभाय इषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण इषुधिमते दुष्कनानां पतये नमो नमो वञ्चते परिवञ्चते स्ताजूनां पतये नमो नमो न चेरवे परिचरायारण्यानां पतये नमो नमस्तकादिभ्यो जिहागुम्भ्यो मुष्टदां पतये नमो नमो शिवभ्यो नक्तन्दरद्भ्यः प्रगन्तानां पतये नमो नमः उष्णीषिणे गिरिचनालकुलुञ्चानां पतये नमो नमः इषुमद्भ्यो तन्वाविभ्यस्तवो नमो नमः आत्मारेभ्यः प्रतिदधारेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यस्तवो नमो नमोऽस्यद्भ्यो विद्यद्भ्यस्तवो नमो नमः आसीनेभ्यश्च दानेभ्यस्तवो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यस्तवो नमो नमः सभाभ्यस्वापदिभ्यश्च वो नमो अश्वेभ्योऽश्वपदिभ्यस्तवो नमः नम आव्याधिनेभ्यो विविध्यन्तेभ्यस्तवो नमो नमः उगणाभ्यस्त्रगुम्भरेभ्यस्तवो नमो नमः गृच्छेभ्यो गृच्छपदिभ्यस्तवो नमो नमो व्रातेभ्यो व्रातपदिभ्यस्तवो नमो नमो गणेभ्यो गणपतिभ्यस्तवो नमो नमो रूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्याक्षुल्लकेभ्यस्तवो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो रथेभ्यो रथपदिभ्यस्तवो नमो नमः सेनाभ्यस्तेनानिभ्यश्च वो नमो नमः क्षत्रेभ्यः सङ्ग्रहेतृभ्यस्तवो नमो नमस्तक्षभ्यो रथकारेभ्यस्तवो नमो नमः कुलालेभ्यः कर्मारेभ्यस्तवो नमो नमः पुण्यष्टेभ्यो निषादेभ्यस्तवो नमो नमः इषुकृद्भ्यो धन्यकृद्भ्यस्तवो नमो नमो मृगजुभ्यश्वनिभ्यश्च वो नमो नमः स्वभ्यस्वपदिभ्यस्तवो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कवर्धने च व्युत्तकेदाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिपिष्टाय च नमो मेधुष्टमाय च सुपदे च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयते च नमो वृद्धाय च संवर्धने च नमो अग्रियाय च प्रथमाय च नमः आशवेटादिराय च नमः शेघ्ययाय च शेभ्याय च नमः ऊर्व्याय च वस्पन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वरदाय च नमो मध्यमाय च अपगल्भाय च नमो जघन्याय च बुद्धियाय च नमः सोऽभ्याय च प्रतिहर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च धान्याय च नमो वन्द्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आशुर्थाय च नमः शूराय च विभिन्दते च नमो ब्रह्मणे च वरोधिने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दन्दुभ्याय च हरण्याय च नमो दृष्टवे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च श्रुतिमते च नमस्तेक्ष्णे च वेदायुधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च वत्थ्याय च नमः काट्याय च नीप्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वृत्याय च नमो वृषाय च वृष्टाय च नमो मेघ्याय च विद्युत्याय च नमः एभ्यजाय च तप्याय च नमो वात्याय च रेश्मिजाय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्ने वधाय च दूरे वधाय च नमो हन्त्रे च हन्यसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय च नमः शम्भवे च भजोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च पार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः शुष्काय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नम इरण्याय च प्रवत्याय च नमः किकुंशिलाय च दक्षिणाय च नमः कवर्धने च पुरस्तुते च नमो गोष्ठ्याय च गृह्याय च नमः सत्याय च गेष्ट्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ट्याय च नमः पाकुम्भव्याय च पजस्याय च नमः शुष्क्याय च हर्त्याय च नमो लोप्याय च लोलप्याय च नमः ऊर्व्याय च ऊर्म्याय च नमः पर्ण्याय च पर्णहृद्याय च नमो भगुरमाणाय च भिक्षते च नमः आक्षिते च प्रक्षिदते च नमो किरिकेभ्यो देवानागुंहृदयेभ्यो नमो क्षीणकेभ्यो नमो विचिन्मत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीमुत्केभ्यः द्रापे अन्धसत्परे दरिद्रन्दीनलोहिता येषां पुरुषाणाम् येषां पशूनाम् अभेर्मारोमो येषां किञ्चनावृत याते रुद्रशिवा तनो शिवा विश्वाह भेषदी शिवा रुद्रस्य भेषदी तजानो मृतजीवसे इमागुं रुद्राय तपसे कवर्धने क्षरद्वीराज प्रभरामहे पतिम्
यथा नश्यपसद्विपदे चतुष्पदे विष्णुं पुष्टं ग्रामे अस्मिन्नातुरं मृडानोर्द्रोतनोमयस्तुधिक्षिरद्वीराय नमसा विधेवते यच्छन्तजोष्टमरुणाजिते पिता तदस्यामतवरुद्रप्रणीतौ मानो महान्तपुतमानो अद्भकं मान उक्षन्तपुतमान उक्षितं मानो वधेः पितरं मोतमातरं प्रजामानस्तनवोर्द्ररीरिषः मानस्तोकेतनजे मान आजुषिमानो गोषुमानो अश्वेषुरीरिषः वीरान्मानोर्द्रभावितो वधेर्हविष्पन्तो नमसा विधेवते आरात्ते गोघ्न उत पूरुषघ्ने क्षरद्वीराय सुन्दमस्मेते अस्तु वृक्षादनो अधिजरेव ब्रूह्यथा जनश्चन्मयच्छद्विरहाः स्तूहि श्रुतं गर्तसञ्जुवानं मृगन्नभिवहत्तमुग्रं मृडाचरित्रेर्द्रस्तमानो अन्यन्ते अस्मन्नेव बन्धुसेनाः परिणोर्द्रस्य हेतुर्वृणक्तुपरित्वेषस्य दुर्मतिर्घाजोः अवस्थिता भगवद्वस्तनश्वमेद्वस्तोकाय करजाय मृडजा मीठुष्टमशिवतमशिवो न स्वना भव परमे वृक्ष आयुधं दिशाचकृत्यं वसान आचरविनाकं विभ्रदाकहि विकिरीदविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रकं हेतजोऽन्यमस्मन्निव बन्धुताः सहस्राणि सहस्रधा वासुभोस्तव हेतजः सा स्वामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशोजे रुद्रारिभूम्यां येषाकं सहस्रजोदने वसन्त्वारिन्मसि अस्मिन् महत्तरनवेऽन्तरिक्षे भवाधि नीलग्रीवा श्रीकण्ठा अश्रवाधाक्षमात्राः नीलग्रीवा श्रीकण्ठाधिपतिं रुद्रा उपश्रिताः ये वृक्षेषु नीलग्रीवाविलोहिताः ये भूतानामधिपतयोभिशिखासक्रवर्तिनः ये अन्येषु विद्यन्ति पात्रेषुभोजनान् ये पथाम्बतिरक्षत ऐलप्रदाजुषितः ये तीर्थानि प्रतरन्तु शकावन्दोरिषङ्गिणः य एतावन्दष्टभोजागं सप्तदिशो रुद्राविदस्थिरे तेषागुं सहस्रजोदने वसन्त्वार्मसि नमो रुद्रेभ्यो जय पृथिव्याञ्जे अन्तरिक्षे जय द्विजेशातो वर्षमिषपस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्द्वास्तेभ्यो नमस्ते लोकजन्तु तेजं विष्णोजस्तरोद्वे स्थितं ओजम्भैर्धामि हर नमः पार्वतीपतये हर हर महादेव त्र्यम्बकं यदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ये ते सहस्रमजितं पाशा मृत्योमर्त्यादहन्तवे तान् यज्ञस्य भाजना सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युन्मे पाहि तथा शिवो महाभिषेकस्नानं समर्पयामि युवं वस्त्राणि पीवसामसा तेजवोर्च्छिद्रामन्दवो सर्गाः अवातिरतमृतान् विश्वाहारतेन मित्रावृणाशतेथे वस्त्रयुग्मं समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यत्सारं पुरस्तात् आयुष्यमग्रं प्रतिपञ्चशुभ्रं यज्ञोपवीतं परमस्तु तेजः यज्ञोपवीतार्थे अक्षतान् समर्पयामि गन्धद्वारान् दुरादर्शान् नित्यपुष्टान् गृहिणीम् ईश्वरीकं सर्वभूतानां तामिहोपवेश्यं गन्धान् धारयामि ॐ अर्चित प्रार्चित प्रजमेधासो अर्चिता अर्चन्दपुत्रका उदवर्णधिष्ठच्युता अक्षतान् समर्पयामि आजनेते प्रायिदूर्वारोहन्त पुष्पणीः कृताश्च पुण्डरीकाणि रुद्रस्य ग्रहा इवे पुष्पाणि समर्पयामि नामपूजां करिष्ये ॐ वामाजी नमः ज्येष्ठाजी नमः रौद्री नमः काल्यै नमः कलविकलिन्यै नमः बलप्रमथिन्यै नमः मनोन्मन्यै नमः नवशक्तिपूजां समर्पयामि ॐ नमो भगवते सर्वभूतात्मने सकलगुणशक्तियुक्ताय योगाय योगपद्मपीठात्मने नमः सुवर्णपीठं कल्पयामि स्वात्मसमस्तपदं शुद्धं तामद्य परमेश्वर अरण्यामिव व्यासं ऊर्जावावाहयाम्यहम् ॐ भूर्भुवस्वरों सशक्तिसाङ्गसायुधवाहन सपरिवार सर्वालङ्कारपूजित श्री साम्सदाजुमूर्तये नमः ॐ भूर्भुवस्वरों आवाहयामि आवाहितो भव समस्थापितो भव सन्निहितो भव निरुद्धो भव अवगण्डितो भव प्रतीक्षणो भव व्याप्तो भव प्रसन्नवरदो भव किमस्वासान्निध्यं गुरु ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् इदमर्घ्यमर्घ्यं वामदेव ऋषिः पङ्क्तिश्चन्दः सदाशिवरुद्रो देवता बिभ्रद्दोर्भिकुठारं मृगभजवरो सुप्रसन्नो महेशः नानालङ्कारदीप्तं सरसिधनिलजो व्याघ्रधर्मात्मवासाः ध्येयो मुक्तापरागामृतरसकलिता द्विप्रभः पञ्चवक्त्रः रक्षः कोटिरकोटितदुहुनरोच्चष्कलोत्तुङ्गमौलिः लं पृथिव्यात्मनेर्मा गन्धं नृप्यामि आकाशात्मनेर्मा पुष्पं नृप्यामि वायुवात्मनेर्मा धूपं नृप्यामि क्षमवृतात्मनेर्मा नैवेद्यं नृप्यामि संसोमात्मनेर्मा ताम्बूलं समर्पयामि गन्धार्पञ्चोपचारी सम्पूज्य
सकलाराधनैस्वर्चितमस्तु द्वादशपूजां करिष्ये। ओं महादेवाय नमः, महेश्वराय नमः, शंकराय नमः, वृषभध्वजाय नमः, कृत्तिवासवे नमः, कामाङ्गनाशनाय नमः, देवदेवेशाय नमः, श्रीकण्ठाय नमः, हराय नमः, पार्वतीपतये नमः, रुद्राय नमः, शिवाय नमः। द्वादशपूजां समर्पयामि। वनस्पतिरसोत्पन्नो गन्धाढ्यो धूपोत्तमः आघ्रेज सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। धूरसि धूर्धोर्वन्तं धोर्भयं भजन्धोर्वामः साम्प्रदायवरुद्रार्मः महागणाधीश्वराय नमः। धूपमाघ्रापयामि साध्यन्द्रिवत्संयुक्तं वह्निना योजितं मया दीपं ग्रहाण देवेश त्रैलोक्यविरापः दीपं दर्शयामि। विश्वामित्र ऋषिः गायत्री छन्दः सविता देवता तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ठम् अमृते भव सत्यन्वर्तेन परिषिञ्चामि। साम्बसदाशिवमूर्तये नमः। महागणाधीश्वराय महानैवेद्यार्थैनं नालिकेरखण्डं च कदलीफलं च महानैवेद्यं निवेदयामि। तत्सदमृतमस्तु अमृतोपस्रमसि स्वाहा। ॐ प्राणाय स्वाहा, ॐ अपानाय स्वाहा, ॐ व्यानाय स्वाहा, ॐ उदानाय स्वाहा, ॐ समानाय स्वाहा, ॐ ब्रह्मणे स्वाहा। कृपया परिरक्षिता मध्ये मध्ये अमृतपानीयं समर्पयामि। साम्बसदाशिवमूर्तये नमः। महागणाधीश्वराय नमः। समर्पितनालिकेरखण्डं च कदलीफलं च महानैवेद्यं विसर्जयामि। अमृताभिधानपति स्वाहा। तृप्तिरस्तु। चण्डेश्वराय नमः। कुम्भोदराय नमः। तृप्तिरस्तु। अधिकपुण्यफलप्राप्त्यर्थे वेदोक्तकर्पूरमङ्गलनीराजने विनियोगः। ॐ सद्यो जातं प्रपद्यामि। सद्यो जाताय वै नमो नमः। भवे भवेनाति भवे भवस्वमां भवोद्भवाय नमः। अमृतान्मूर्तये नमः। महागणाधीश्वराय नमः। वेदोक्तकर्पूरमङ्गलनीराजदीपं दर्शयामि। रक्षां धारयामि। ॐ ज्ञानान्त्वा गणपतिं भवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः सीदसादनं श्रीविघ्नेश्वराय नमः। ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः। राजाधिराजाय प्रसह्यसाहिने नमो वजं वै श्रवणाय कुर्महे। समे कामां कामकामाय मह्यं कामेश्वरो वै श्रवणो दधातु। कुबेराय वै श्रवणाय महाराजाय नमः। पर्याप्त्या अनन्तराजाय सर्वस्तोमोतिरात्र उत्तममहर्भवति। सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति। सर्वं जगति यो वेदादोस्वरः प्रोक्तो वेदान्तेन प्रतिष्ठितः तस्य प्रगतिरेतस्य यः परः स महेश्वरः। साम्बसदाशिवमूर्तये नमः। महागणाधीश्वराय नमः। वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि। यानि कानि च पापानि सर्वाणि प्रकृतानि च
तानि तानि विनश्यन्ति प्रदक्षिणे पदे पदे पापोऽहं पापात्मा पापसम्भवः त्राहि मां कृपया देव शरणागतवत्सल प्रदक्षिण नमस्कारादि सर्वोपचार पूजा समर्पयामि पश्चात् प्रसन्न पूजां करिष्ये महादेवाय नमः महेश्वराय नमः शंकराय नमः वृषभध्वजाय नमः कृत्तिवासुदे नमः कामाङ्गनासनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीपतये नमः रुद्राय नमः शिवाय नमः प्रसन्नपूजां समर्पयामि प्रसन्नार्घ्यं समर्पयामि सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकन्नकाय नमः लंबोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः भालचन्द्राय नमः गजाननाय नमः महागणपतये नमः प्रसन्नपूजां समर्पयामि प्रसन्नार्घ्यं समर्पयामि यस्य स्मृत्यादनामोक्त्या पूजा चक्रियादिषु न्यूनं सम्पूर्णतां याति सद्यो वन्दे तमच्युतम् इतः पूर्वं प्राणबुद्धिदेहधर्माधिकारः याग्रत्स्वप्नवृत्त्यवस्थासु मनसा वाचा कर्मणास्ताभ्यां पद्भ्यामुदरेण शस्या यत्स्मृतं यत्कृतं यद्दत्तं यदुक्तं यदाचरितं तत्सर्वं ब्रह्मार्पणं भवतु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै सदाशिवायेति समर्पयामि अनेन मङ्गलशिवाराधनकर्मणा श्रीपरमेश्वरः प्रीयतां तत्सद्ब्रह्मार्पणं भवतु स्वस्ति श्रद्धां मेधां यशःप्रज्ञां विद्यां बुद्धिं श्रियं बलम् आयुष्यं तेजमारोग्यं देहि मे परमेश्वरा ॐ इडादेवहोर्मनुर्यज्जनेर्बृहस्पतिरुक्थामदानिषगं सिषद्विश्वे देवासोक्तवाचः पृथिवीमातर्मामाहिकं श्रीर्मधुमनिष्ये मधुजनिष्ये मधुभक्ष्यामि मधुवदिष्यामि मधुपतीं देवेभ्यो वाचबुद्ध्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुवदन्तु ॐ शान्तिः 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 हरिः ॐ।